अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः अस्मत्परमेष्टिगुरुभ्यो नमः। అందరూ ఒక్కసారి భగవద్ధ్యానం చేసుకోండి. మీ తల్లిదండ్రులకు, గురువులకు, కులదైవానికి, అలాగే అలమేలు మంగా సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి ఒకసారి నమస్కారం చేసుకోండి. మనస్ఫూర్తిగా నమస్కరించుకోండి. అలమేలు మంగ వరద గోవింద గో. ప్రాణాయామం తెలిసిన వారైతే ప్రాణాయామం చేసుకోండి. తెలియని వారు బాగా గాలి పీల్చి వదలని 3 సార్లు. మీ కుడి తొడపైన ఎడమ చేయి ఇలా, పైన కుడి చేయి ఇలా పెట్టుకోండి. మగవాళ్ళు, ఆడవాళ్ళు, దంపతులుగా ఉంటే ఆడవాళ్ళు మగవాళ్ళను స్పర్శించండి, తగలండి. నేను చెప్పేటువంటి మంత్రాలు చెప్పగలిగితే పలకండి, లేదా సంకల్పం చేసుకోండి మనస్ఫూర్తిగా. గురుభ్యశ్చ తద్గురుభ్యశ్చ నమో వాకమధీమహే వృణీమహే చ తత్ర ఆత్యౌ దంపతీ జగదాంపతి. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్యద్విరదవక్త్రాద్యాః పారిషద్యా పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమ ఆశ్రయే. గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య విష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయవరార్తే శ్రీ శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే అష్టావింశతమే కలియుగే ప్రథమపాదే జంబోద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోర్దక్షిణదిగ్భాగే కృష్ణా కావేర్యోర్మధ్యదేశే ఆదివరాహక్షేత్రే సువర్ణముఖరీ ఉత్తరదిగ్భాగే పద్మసరోవరీ తీర్థసమీపే శుకపురి అగ్రహారే అస్మిన్ వర్తమానే వ్యవహారిక చాంద్రమానేన ప్రభవాది షష్ఠిశ్రీ విజయాభ్యుదయనామ సంవత్సరానామధ్యే మంగళకర శోభకృతనామ సంవత్సరే దక్షిణ ఉత్తరాయణే హేమంత ఋతౌ మాఘమాసే పుష్యమాసే కృష్ణపక్షే ద్వాదశ్యాం శుభదితౌ వాసరః భౌమ్యవాసరయుక్తాయాం పూర్వాషాఢానక్షత్రయుక్తాయాం శ్రీవిష్ణుయోగ శ్రీవిష్ణుకరణ శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయామస్యాం శుభదితౌ శ్రీ భగవదాజ్ఞా భగవత్ప్రీత్యర్థం శ్రీమన్నారాయణ ప్రీత్యర్థం అస్య దేవదేవస్య భగవతో వాసుదేవస్య శ్రియపదే పురుషోత్తమస్య అగణితానేక కళ్యాణ గుణగణైకతానస్య అపార కారుణ్య సౌశీల్య సౌహార్త సౌందర్య వాత్సల్య ఐశ్వర్య మహోదదే జగద్రక్షణార్థం అవతీర్ణస్య శ్రీ అలమేల్ మంగా సమేత శ్రీనివాస స్వామినః ప్రీత్యర్థం విశేషతః యజమానస్య గోత్రోద్భవస్య మీ యొక్క గోత్రము, మీ పేరు, మీ భార్య పేరు, ఇంట్లో పెద్దవాళ్ళ పేర్లు, పిల్లల పేర్లు అన్నీ కూడా ఒకసారి స్మరించుకోండి. మమా చెప్పండి. మమా చొల్లుంగో. ఉంగ పేరు, గోత్రం, నక్షత్రం எல்லாமே ஸ்மரணம் பண்ணிக்கோங்கோ. மமா சொல்லுங்கோ. மம க்ஷேம ஸ்தைர்ய தைர்ய வீர்ய விஜய அபய ஆயுஹு ஆரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ధనకనక వస్తువాహన అభివృద్ధ్యర్థం మహాలక్ష్మ్యాః పరిపూర్ణ కృపాకటాక్ష సిద్ధ్యర్థం ప్రాప్తిదలక్ష్మీ చిరకాల సంరక్షణార్థం అప్రాప్తిదలక్ష్మీ ప్రాప్త్యర్థం శ్రీ మహాలక్ష్మ్యాః ప్రీత్యర్థం విశేషతః. దేనికోసమైతే ఈ యొక్క కళ్యాణోత్సవాన్ని మీరు అమ్మవారికి నిర్వహిస్తున్నారో, సేవ చేసుకుంటున్నారో, ఆ యొక్క కోరికను ఒక్కసారి సంకల్పం చేసుకోండి, అమ్మవారికి విన్నవించుకోండి. எதனால நீங்கள் இந்த கல்யாணோत्सव பண்றீங்களோ இதெல்லாம் ஒரு வாட்டி தாயாருக்கு பிரஜ்ஞாபனம் பண்ணுங்க. जिस कामना के लिए आप ये कल्याणोत्सव कर रहे हैं उस कामना को एक बार स्मरण कीजिए.
मम जपने मम बोलिए मम मनोभीष्ट फल सिद्ध्यर्थम श्री महालक्ष्म्याः परिपूर्ण कटाक्ष सिद्ध्यर्थम श्री अलमेल्मंगा समेत श्रीनिवास नित्य कल्याण महोत्सवम आचार्य अनेन सहायेन कारयिष्ये. ఒక గంట సేపు అమ్మవారి యొక్క కైంకర్యం ఉంటుంది. భక్తి శ్రద్ధలతో అమ్మవారిని దర్శించి అనుగ్రహానికి పాత్రులవ్వాలని కోరుకుంటున్నాం. భగవతో బలేన భగవతో వీర్యేన భగవత్ తేజసాం ప్రియే పద్మిని పద్మహస్తే పద్మాలయే పద్మదళాయతాక్షి విశ్వప్రియే విష్ణుమనోనుకూలే త్వత్పాదపద్మం మయి సన్నిಧತ್ಸ್ವ. ನಮಃ ಪದ್ಮಾವತ್ಯೈ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಒಂದು ಸಿಂಹಾಸನದಲ್ಲಿ ಶ್ರೀನಿವಾಸ ದೇವರು ಅತ್ಯಂತ ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಅಲಂಕೃತರಾಗಿ ಭಕ್ತರನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇದ್ದರೆ, ಮತ್ತೊಂದು ಸಿಂಹಾಸನದಲ್ಲಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಅಲಂಕೃತರಾಗಿ ವಿರಾಜಿಸುತ್ತಾ ಭಕ್ತ ಕೋಟಿಯನ್ನು ಉದ್ಧರಿಸ್ತಾ ಇರುವಂತಹದ್ದು. ಹೀಗೆ ಶ್ರೀನಿವಾಸ ದೇವರು ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಆರಂಭವಾಗ್ತಾ ಇದೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ, ಅದನ್ನು ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಕರೆಯುತ್ತಾರೆ. ಇವರು ಹೇಳತಕ್ಕಂತಹ ವಿಚಾರಗಳನ್ನು ಕೇಳಿ ಬ್ರಾಹ್ಮಣರು ಸ್ವಸ್ತಿ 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 ಅಂತ ಹೇಳ್ತಾರೆ. ಆದ್ದರಿಂದ ಇದನ್ನು ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅಂತ. ಇದರಿಂದ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿ ಆಗ್ತದೆ. ಆದ್ದರಿಂದ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಹೀಗೆ ಹೆಸರು ಬಂದಿರುವಂತಹದ್ದಾಗಿದೆ. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತಾರೆ. ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿದ ನಂತರ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪೂರ್ಣಗೊಳಿಸಿ ಜಗದೊಡೆಯನ ಮುಂಭಾಗದಲ್ಲಿ ನಿಂತು ಪೂಜೆಯನ್ನು ಸಲ್ಲಿಸಿ ನಾವೀಗ ನೋಡ್ತಾ ಇರತಕ್ಕಂತಹ ಕಂಕಣ ಏನಿದೆ, ಆ ಕಂಕಣ ಮತ್ತು ಜನಿವಾರ ಇವುಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಕ್ಕಂತಹದ್ದು. ಜಗದೊಡೆಯನ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ತಾರೆ, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ನಂತರ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಕ್ಕಂತಹದ್ದು. ಅದಾದ ನಂತರ ಕನ್ಯಾದಾನಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ಜಗದೊಡೆಯನಿಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯಭಾಗದಲ್ಲಿ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇಟ್ಟು ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸಿ ನಂತರ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಆ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ಜಗದೊಡೆಯನಿಗೂ ಹಾಗೂ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೆ ಸಮರ್ಪಣೆ ಮಾಡಿ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಜಗದೊಡೆಯನ ಸಿಂಹಾಸನಕ್ಕೋ ಅಥವಾ ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೋ ಅರ್ಪಿಸುತ್ತಾರೆ. ಹೀಗೆ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಪೂರ್ಣಗೊಳಿಸಿ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಜಗದೊಡೆಯನ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಆ ಮಾಂಗಲ್ಯದ ಧಾರಣೆಯನ್ನು ಮಾಡಿಸ್ತಕ್ಕಂಥದ್ದು. ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದರೆ ವಾದ್ಯಕಾರರು ವಾದ್ಯಗಳನ್ನು ವಾದಿಸುತ್ತಾ ಆ ತಾಯಿಯ ಸೇವೆಯಲ್ಲಿ ನಿರತರಾಗ್ತಾರೆ. ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ಆ ಪದ್ಮಾವತಿಯನ್ನು ಶ್ರೀನಿವಾಸ ದೇವರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಈ 1 ಗಂಟೆಯ ಕಾಲ ಪೂರ್ಣವಾಗಿ ಆ ತಾಯಿಯ ಮತ್ತು ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಮನಸ್ಸನ್ನು ಲಗ್ನವಾಗಿ ಮಾಡಿಸಿಕೊಂಡು ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಅವರಿಬ್ಬರ ಅನುಗ್ರಹಕ್ಕೆ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾತ್ರರಾಗುವಂತಹ ಸದವಕಾಶ ಇದು ನಮ್ಮೆಲ್ಲರಿಗೆ ಬಂದೊದಗಿದೆ. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ಬಹಳ ಸೌಹಾರ್ದತೆಯಿಂದ ಈ ಕಾರ್ಯಕ್ರಮದ ನೇರ ಪ್ರಸಾರವನ್ನು ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಕುಳಿತೇ ನೋಡುವ ಭಾಗ್ಯವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ಇಂತಹ ವಿಶಿಷ್ಟವಾಗಿರ್ತಕ್ಕಂತಹ ಅವಕಾಶವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಸದುಪಯೋಗಪಡಿಸಿಕೊಳ್ಳೋಣ. ಬಂಧು ಮಿತ್ರರು ಎಲ್ಲರನ್ನೂ ಕೂಡ ಭಾಗಿಗಳನ್ನಾಗಿ ಮಾಡುತ್ತಾ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವು ಪಾಲ್ಗೊಳ್ಳೋಣ. ಸುಕೃತಂ ತಿಲಮಾತ್ರ ತುಲ್ಯಮೀಶ ಕ್ರಿಯತೆ ನೈವ ಮಯೈಕ ವತ್ಸರೇಪಿ ಅಪಿತು ಕ್ರಿಯತೆ ಸದಾಗಪೂಗ ಪ್ರತಿಯಾಮಂ ಸಕಲೇಂದ್ರಿಯೈರ್ಮುಕುಂದ. ಎಲ್ಲ ಇಂದ್ರಿಯಗಳಿಂದ ಅನೇಕ ಜನ್ಮಗಳಿಗೆ ಆಗುವಷ್ಟು ಪಾಪವನ್ನು ನಾನು ಸಂಪಾದನೆ ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಪುಣ್ಯ ಸಂಪಾದನೆ ಸಂವತ್ಸರ ಕಾಲದಲ್ಲಿಯೂ ಕೂಡ ಒಂದು ಎಳ್ಳಿನ ಕಾಳಿನಷ್ಟು ಕೂಡ ಆಗ್ತಾ ಇಲ್ಲ. ನಿನ್ನ ಕರುಣೆ. ಆದ್ದರಿಂದ ಇಂದು ನಾವು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗಿ ಪುಣ್ಯಾರ್ಜನೆ ಕಾರ್ಯದಲ್ಲಿ ನಾವು ನಿರತರಾಗಿದ್ದೇವೆ. ಇಂತಹ ಕರುಣೆ ಸರ್ವದಾ ನಮ್ಮೆಲ್ಲರ ಮೇಲಿರಲಿ.
ಹೇ ತಾಯಿ ಪದ್ಮಾವತಿ ಎಂಬುದಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ಹಾಗೂ ಭಗವಂತನನ್ನು ಪ್ರಾರ್ಥಿಸಿ ಧನ್ಯರಾಗೋಣ. ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣ ಪ್ರಾರಂಭವಾಗಿದೆ, ಕೇಳಿ ಕೃತಾರ್ಥರಾಗೋಣ. ओम कृष्णः असि आघरेष्ठ इत्याघरे सः अग्नये त्वाः स्वाहा वेदिः असि बर्हिषे त्वाः स्वाहा बर्हिः असि वेदसृगभ्यः त्वाः स्वाहा दिवे त्वाः अन्तरिक्षाय त्वाः पृथिव्यै त्वाः वेदि स्वाधा पितृभ्यै पितृभ्यः ऊर्ध्वभवा बर्हिषद्भ्यै बर्हिषद्भ्यः ऊर्जा पृथिवी गच्छता विष्णः स्तोमः असि पूर्णामृतसमित्योर्नामृतसं शृणामि स्वाधस्समितिषु आधस्थां देवेभ्यः गन्धर्वः असि विश्वावसुरिति विश्वावसुः विश्वस्मात् ईदतः यजमानस्य परिधिरिति परिधिरः ईडितः इन्द्रस्य बाहो असि दक्षिणः यजमानस्य परिधिरिति परिधिरः ईडितः मित्रावरुणावति मित्रावरुणो त्वाः उत्तरतः परिधिधत्ताहं कृपया धर्मणा यजमानस्य परिधिरिति परिधिः ईडितः सूर्यः त्वाः पुरस्तात् पातोकस्याः चिते अभिदस्यादित्यभिदस्याः वीर्यात्रमिति वीतिहात्रं त्वाः कवेः मन्दमिति मन्दं समिति धीमहि अग्ने बृहन्तम् अध्वरे विसायन्ते इति सासूनां रुद्राणाम् आदित्यानां सदसि सीताजुः बभर्देच्च बाभर्दे ध्रुवा असि घृतायै नाम्ना प्रियेण नाम्ना प्रिये सदसि सीतायेताः सुरन्ने सुकृतस्येति सुकृतस्य लोके ताः विष्णो इति पाहि पाहि यज्ञं पाहि यज्ञपतिमिति यज्ञपतिं पाहि माम् यज्ञनियमिति यज्ञनियं भुवनम् असिमिति प्रदस्व अग्ने यतः इदं नमः त्वयति देवयज्ञाय इति देवयज्ञायै उपभरदित्युपभर्जयति देवः त्वाः सविता त्वयति देवयज्ञाय इति देवयज्ञायै विष्णो इत्यग्ना विष्णो मा अवेदि क्रमिशम् प्रीति जिहादां मासमिति ताप्तं लोकं मे लोकगताविति लोकागतो कृणुतं विष्णोः स्थानम् असि इतः इन्द्रः कृणोति वीर्याणि समारभ्येति साम् आरभ्य ऊर्ध्वः अध्वरः दिवि स्पृशमिति दिवि स्पृशम् अकृतः यज्ञः यज्ञपतेरिति यज्ञपतेः इन्द्रावानिति इन्द्रावाने स्वाहा बृहत् भाहि महाग्ने दुश्चरितादिदुश्चरितात् येति महासुचरित इति सुचरितेः भजामघस्याजिरासि शान्ति ज्योतिषा ज्योतिः अन्ताहं वाजस्य महापृथवेनेति प्राथवेन ग्राभेणेत्युतो ग्राभेण उदिति अग्रभीत अथापत्नानि इन्द्रः मे निग्राभेणेति निग्राभेण अधरान् अकः उद्गाभमित्युतो ग्राभं च ग्राभमिति निग्राभं च ब्रह्मदेवाः अभिवधन् अथापत्नानि इन्द्राग्नि इन्द्राग्ने मे विशोचीनानि इति अस्यताः वसुभ्यैति वसुभ्यः त्वाः रुद्रेभ्यः त्वाः आदित्येभ्यः त्वाः अक्तां विहाणाः वियन्तु वयः
प्रजापति प्राजाभ्योनिं मा निरते वृक्षं येति व्यायन्तापः ओषधयः बृहदयः सात्यो गच्छातः वृष्ट्यो येति वीरया आयुष्मा इत्यायुः वाः अग्नेः असि आयुः मे पाहि चक्षुष्पा इति चक्षुः वाः असि चक्षुः मे पाहि वा असीयां परिधिमिति परिधि अग्नेः असि चक्षुः मे पाहि ध्रुवा असीयां परिधिमिति परिधि पर्यधत्था इति पर्यधत्था देवा पणिभिः पणिभिः वीयमानः तां देयेताम् अन्विति योनौ भरामेना इति एषः अपचेदयाता इत्यपचेदयात यज्ञस्यापातः उपासमिति इदं सर्गस्रावभागा इति सर्गस्रावा भागाः स इषाभ्यन्तः प्रस्तरेष्ठा इति प्रस्तरे सा परेषद इति परेः सदः च देवाः इमां वाचम् अपीति सद्य अस्मिन् बर्हिषि मादयध्वम् अग्नेः माम् अपन्नगृहस्येत्यपन्नगृहस्य सदसि साधयामि सुम्नाय सुम्निनी इति सुम्ने महाधत्तम् धुरि धुर्यौ पातम् अग्नेः अदब्धायो इत्यदब्धा आयो असीत तनो इत्यसीत तनो पाहि महा अज्ञातिमः पाहि प्रसिद्ध्या इति प्रासिद्धिः पाहि दुरिष्ट्या इति दोः इष्टैः पाहि दुरत्मन्या इति दोः आत्मन्यै पाहि दुश्चरितात् इति दोः चरितात् अविषं नः पिचं कृणो सुषदेति सुसदा योनिः स्वाहा देवाः विदकिति गातो विदः गातं विद्वा गातं इदा मनसः पदे इमां नः देवा देवेदो यज्ञा स्वाहासि स्वाहावादे भावामिन्द्राग्नि इन्द्राग्ने आवध्यै भारतः सह मातगच्छैः उभा दादारो ईशां नयेनामुभावादस्य दादये हुवे वाम् अस्रवमहे भोरिदावत्करेति भोरिदावते तराः वाग्मिजामातुरिति बीजामातुः उत वाघास्यादासे अथा सोमस्य प्रयतीति प्रायति युवाभ्यामिति युवाभ्याम् इन्द्राग्ने इति इन्द्राग्ने सोमो जनयामि नव्यम् इन्द्राग्ने इति इन्द्राग्ने नवतें पुरः दासपत्नेति दासपत्नेः अधोनुदं साकां यज्ञेन कर्मणा आद्य इन्द्राग्ने इति इन्द्राग्ने वृत्रहणेति वृत्रहणः उभाहि सुहवेति सुहवा यो हविमेता वाजं सद्यः उषते धेष्ठा भयम् ऊर्ध्वः पदे रथं न वाजसादय इति वाजा सातजेः धिये भूषण्ये अयुज्महे वधस्पथ इति वधः वधः परिपटिमिति परिपटिः वधस्यागामेन कृतः अभेदे आनटे अर्कं सहानहारासते सुरुध इति सुरुधः सुरुधः चन्द्राग्रा इति चन्द्राग्राः धियं धियमिति धियं धियं शेषराधिपेति पूषा क्षेत्रस्यापतिना वयं हितेनैव धियामसि गाम् अश्वं पोषयिष्णो एति सह नः मृडति ईदृशे क्षेत्रस्यापतेः मधुमन्तमिति मधुमन्तम् ऊर्मिं धेनुः इवापयः अस्मासु दुष्वा दुष्टमिति मधुश्रुतं घृतम् इव सुपूतमिति सुपूतं हृतस्य नः पदयः मृडयन्तु अग्नेयपथेति सुपथा आदाये अस्मान् विश्वानि देवा
वयुनानि विद्वान् योधि अस्पते जुहुराणां येनः भूयिष्ठां ते नमः मुक्तिमिति नमः मुक्तिं विधेमायेति देवानाम् अपिति पंथाम् अगन्मायते षट्नवमादते प्रबोधमिति प्राबोधम् अग्निः विद्वान् सः सहायित वोहदा सह अध्वरान् सह ऋतून् कल्पयाति यदेवाहिष्ठां तद् अग्नये बृहत् अच्छा विभावसो इति विभावसो महिषी इवा त्वदेरये तद् वाजाः उदितीरते अग्ने त्वां पारयानव्यः अस्मान् स्वस्तिभिः अदिति दुर्गानीति दोगानि विश्वावोः च पृथ्वी बहुला नः उर्वी भवद्रोगाय तनयाय संयोत्ताम् अग्ने व्रतपा इति व्रतपाः असि देवः येति मध्येषु आत्वं यज्ञेषु ईज्यहायते वहावयं प्रमिनामेति प्रामिनाम व्रतानि विदुषां देवाः अविदुष्टरा सहितविदुः तरासः अग्निः तद् विश्वं यदि वृणाति विद्वान् येभिः देवान् ऋतुभिः कल्पयाति आपः दन्तो जीवसे दीर्घायुत्वाय दीर्घायुत्वाय वर्तसे ओषधे त्राय स्वाय नमो सदिते स्वादिते माय नमो हिगंसिः देवस्रोरिति देवास्रोः एतानि प्रदेवे स्वस्ति उत्तराणि चतुर्दराणि असिया आपः अस्मान् मातरः सुन्धन्तु घृतेन घृतपुव इति घृतपुवः पुनन्तो विश्वम् अस्मदेव्येति वहन्तु रिप्रामुदिति आभ्यः शुचिः येति भूतः ये मे सोमस्य तनोः असि तनवं मे पाहि महीनां वयः असि वच्चोधा इति वत्सः धाः असि वत्सः मयि धेः वृत्रस्य गणेनिका असि चक्षुष्पा इति चक्षुः पाः चक्षुः मे पाहि त्वदिरिदिपदे त्वाः पुनातो वाक्पदिरिति वाक्पदे त्वाः पुनातो देवः त्वाः सुविता पुनातो अच्छिद्रेण विवित्तेन वसोः सूर्यस्य रश्मिभिरिति रश्मिभिः ते पवित्रपद इति पवित्रपदे पवित्रेण आत्मैः कं पुणे तदे सखेयं येति वः देवा सहायीमहे सत्यधर्मानः अधुरे यत् वः देवा सह आतुर इत्यातुरे यज्ञया सह हवामहे इन्द्राग्नि इति इन्द्राग्नि इत्यावा पृथिवी इति द्यावा पृथिवी आपः ओषधिः त्वां दीक्षानाधिपतिरित्यधिपतिः असि इह महासन्तं पाहि आगोच्या इत्यागोच्यै प्रयुजयति प्रायुजे अग्नये स्वाहा मेधायै मनसे अग्नये स्वाहा दीक्षायै तपसे अग्नये स्वाहा सरस्वत्यै पूष्णे अग्नये स्वाहा देवी बृहदेः विश्वसम्भव इति विश्वसम्भवः जावा पृथिवी पृथिवी गुरु अन्तरिक्षं बृहस्पतिः नः हविषा वृधातो स्वाहा विश्वे देवस्य नेतो मत्तः वृणीता सख्यं विश्वे रायः यशोध्यसे जम्नां वृणीता पुष्यसे स्वाहा सामयोरित्यके सामयोः शिल्पे इति सहते इति वां येति रभेते इति महापादं येति अस्य यज्ञस्य उदृच इत्युदृचः इमां धियं शिक्षमाणस्य देवाकृतोः दक्षं वरुणसमिति साधीयया अतिथि विश्वा इदातरे मासु धर्मानमिति सुधर्माणम् अदिति नावं गृहेम ओर्ग असि आङ्गिर
रसि ऊर्णमृदा इत्योर्णमृदाः ऊर्जं मे गच्छ पाहि मामामागंसि हे विष्णु शर्मा असि शर्मा यजमानस्य शर्मा मे गच्छ नक्षत्राणां मा अधिकाशात् पाहि इन्द्रस्य योनिः असि मामाहिगंसि हे कृष्ये त्वास्य इति सो विप्लाभ्य इति सो विप्लाभ्यः स्वाहा ओषधीभ्यगित्योषधीभ्यः उपस्था इति सो उपस्थाः देवः वनस्पतिः ऊर्ध्वा महापाहि एति उदृच इत्युदृचः स्वाहा यज्ञं मनसा स्वाहा द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्यां स्वाहा उरोः अन्तरिक्षात् स्वाहा यज्ञं वातायति देवी मनामहे सुमृडीकामिति सोमृडीकाम् अभिष्टये वच्चोधामिति वच्चाधाम् यज्ञवासमिति यज्ञवासं सुपारेति सोपादानः असते वसे ये देवाः मनो जाता इति मनः जाताः मनो युज इति मनः युजः सुदक्षा इति सुदक्षाः दक्षपितार इति दक्षपितारः तेनः पान् तेनः अवन्तो तेभ्यः नमः तेभ्यः स्वाहा त्वं स्विति जागृहि वयं स्विति मन्दिषि उपायानः स्वस्तये प्रभो नः पुनः ददः त्वम् अग्ने व्रतपा इति व्रत असि देवः येति मत्येषु आत्मं यज्ञेषु इत्यः विश्वे देवाः अवीति मां येति अववृत्यन् पूषा धन्या सोमः राधसा देवः सविता वसुधावेति वसुधावा रास्वयत् सोमायेति भूयः भरमा पृणन् पूर्त्याविति राधिमा अहम् आयुषा चन्द्रम् असि मम भोगाय भव वस्त्रम् असि मम भोगाय भव उष्णा असि मम भोगाय भव अयः असि मम भोगाय भव छागः असि मम भोगाय भव मेषः असि मम भोगाय भव वायवे त्वाहा वरुणाय त्वाहा निरुच्य इति निरुच्यै त्वाहा रुद्राय त्वाहा देवी आपः अपानपादयः ऊर्मिः अविष्यः इन्द्रियावानिति इन्द्रियावाने मदिन्तमहातं महामावेति क्रमिशम् अच्छिन्नं तत्त्वं पृथिव्याः अन्विति केशं भद्रात् अभीति श्रेयः पेदिः बृहस्पतिः पुरयेतेति पुरः एताते अस्तु अत ईम् अवेदिष्य परे येति पशुजाः आरे शत्रून् कृणुहि सर्ववीर इति सर्ववीरः येति इदम् अगणनादेव गजनमिति देवागजनं पशुजाः विश्वे देवाः यत् अजुषन्त पूर्वे ऋक्षामाभ्यामित्रक्षामाभ्यां यजुषा सन्तरन्त इति तरतहारायः पोषेण समिति ईशामदेमा
समिति भव भ्राजं गच्छाजो असीर्ता मनसा जुष्टा विष्णवे दस्यातेः सवस इति सत्य सवसः सवगिति प्रासवे वाचः यन्त्रम् असीजा स्वाहा शुक्रम् असि अमृतम् असि वैश्वदेवमिति वैश्वदेवं हविः सूर्यस्य चक्षुः येते अरुहम् अग्नेः अक्षणः कनीनिकाप्यते एतसेभिः ईयसे भ्राजमानः विपश्चिता आच्यते असि मना असि धीः असि दक्षिणा असि यज्ञया असि क्षत्रिया असि अदितिः असि उभयगतशीर्ष्णेत्युभयतः शीर्ष्णिः सा नः सुप्राचीतिषु प्राचीः सुप्रतीचीतिषु प्रतीचिः समिति भवामित्रः त्वा परिबध्नातु पूषा अध्वनः पातु इन्द्रायाध्यक्षाय चधि अक्षाय अन्विति स्वाहा माता मन्यताम् अन्विति पिता अन्विति भ्राता सगद्भ्यैति सा गर्भ्यः अन्विति सखा सयोच्छगिति सा योच्छः सा देवी देवम् अच्छायिः इन्द्राय सोमं रुद्रः स्वाहा येति वर्तयतु तस्य पथा सत्ये सोम सखेति सोम सखा पुनः येति सः रय्या वस्वी असि रुद्रा असि अदितिः असि आदित्या असि शुक्रा असि चन्द्रा असि बृहस्पतिः त्वा सुम्ने रण्वतो रुद्रः वसुभिरिति वसुभिर्येति चिकेतो पृथिव्याः त्वाः मूर्धन् येति चिघर्मि देवयजन इति देवाय जने इडायाः पदे घृतवतीति घृतवती स्वाहा परिलिखितमिति परिलिखितं रक्षः परिलिखिता इति परिलिखिताः अराधयः इदम् अहं रक्षसः ग्रीवाः विधि गन्धामि यः अस्मान् द्वेष्टियं च वयं द्वेष्मः इदम् अस्य ग्रीवाः विधि गन्धामि अस्मै इति राजः त्वयिति राजः त्वये राजः समिति देवी देव्या उर्वश्या अवश्य स्वाद्वष्टिमदीते सभेया रेता इति सुरेताः रेतः धाना वीरं विदेयातव सन्दृशीति सन्दृशीमा अहं राजः पोषेणामीति योगम् अगुंसुनातेः अगुंसो पृच्छ्यताः परुषा परुः गन्धः तेः कामम् अवतो मदाय रसः अच्युतः अमात्यः असि शुक्रः तेः ग्रहः अभिदित्यां देवां सवितारम् ओन्योः कविक्रतुमिति कविक्रतुम् अर्चामि सत्यसवसमिति सत्यसवसम् रत्नधामिति रत्नधाम् अभिति प्रियं मदिम् ऊर्ध्वा यस्य अमतिः भाति हिरण्यपानिरिति हिरण्यपानिः अमिमीता सुक्रतरिति सुक्रतुः कृपा सुवः प्रजाभ्य इति प्राजाभ्यः त्वाः प्राणायेति प्राणाय त्वाः व्यानायेति व्यानाय त्वाः प्रजा इति प्राजाः त्वाम् अनुप्रेति अनिः प्रजा इति प्राजाः त्वाम् अनुप्रेति अनन्तु क्रीणामि ऊर्जस्वन्तं भयस्वन्तं वीत्यावन्तमिति वीत्यावन्तम् अभिमाति साहमित्यभिमाति साहं शुक्रं ते शुक्रेण क्रीणामि चन्द्रं चन्द्रेण अमृतम् अमृतेन संयते ते गोः अस्मै इति चन्द्राणि तपसा तनोः असि प्रजापतेरिति प्रजापतेः वर्णः तस्याः तेः सहस्रपोषमिति सहस्रा पोषं पुष्यन्त्याः चरमेण सुना क्रीणामि अस्मै इति तेः बन्धुः मयि तेः राजः श्रयन्ताम् अस्मै इति ज्योतिः सोमविक्रयिणीति सोमविक्रयिणी तमः मित्रः नः येति सुमित्रधा इति सुमित्रधाः इन्द्रस्य ऊरुम् एति विशा दक्षिणम् उशन् उशन्तम् स्योनः स्योनम् स्वानभ्राज अङ्गारे बम्भारे हस्तासु हस्तेषु हस्ताकृशानविति कृशानो येते वः सोमक्रयणा इति सोमक्रयणाः तान् रक्षध्वम् मा वहादभन्ने आयुषा स्वायुषेति सो आयुषा उदिति ओषधीनां रसेना उदिति पर्जन्यस्य सुष्मेना उदिति अस्ताम् अमृतान्
अनो उरु अंतरिक्षम् अन्विति हि आदित्याः सदः असि आदित्याः सदः येति सीता अस्तभ्ना ऋषभः अंतरिक्षम् अमिमीता परिमाणम् पृथिव्याः येति असीदते विश्वावनानि सम्राट् सम्राट् विश्वायते तानि वरुणस्य तानि वनेषु वीति अंतरिक्षम् तथा नावाचो अर्भत्स्वित्यर्वते सोपयः अग्नियासो हेस्वेति हृदो वरुणः वीक्षो अग्निम् दिवि सूर्यम् अदधाते सोमम् अद्रौ उदिति भूत्याम् जातवेद समिति जाता देवम् वहन्ति केतवः दिशे स्वाया सूर्यम् उस्रौ येति इदम् धूर्णाः विदुः साहो अनस्योति अवीरहणावित्यवीराहणौ ब्रह्मचोदनामिति ब्रह्मचोदनौ वरुणस्य स्कम्भनम् असि वरुणस्य स्कम्भसज्जनमिति स्कम्भसज्जनम् असि प्रत्यस्य इति प्रतिस्तः वरुणस्य वासः प्रेति च वस्वा भुवः पतेः विश्वानि अभीति धामानि मा त्वाः परिपरीति परिपरी विदते मा त्वाः परिपन्थिन इति परिपन्थिनः विदन्ने मा त्वाः मृगाः अघाय इत्यघायवः मा गन्धर्वः विश्वावसुरिति विश्वावसो एति जगदेशेनः भूत्वा परेति पदा यजमानस्य नः गृहे देवैः सर्गस्कृतम् यजमानस्य स्वस्य यनीति स्वस्ति अयनी असि अपीति बन्धाम् अकस्महि स्वस्तिगामिति स्वस्तिगानेहदमुजेन विश्वाः परीति दृढा वृणक्ति विन्दते वसो महामित्रस्य वरुणस्य चक्षसे महादेवाय तते ऋताम् सपर्यदा दूरे दृश इति दूरे दृशेः देवजातायेति देवाजाताय केतवे दिवः पुत्राय सूर्याय पुंसता वरुणस्य स्कम्भनम् असि वरुणस्य स्कम्भसज्जनमिति स्कम्भसज्जनम् असि उन्मुक्त इत्युक्तः वरुणस्य वासः अग्नेः आदित्यम् असि विष्णवे त्वाः सोमस्य आदित्यम् असि विष्णवे त्वाः अतिथेः आदित्यम् असि विष्णवे त्वाः अग्ने त्वाः रागस्फोटदावन्न इति रागस्फोटदावन्ने विष्णवे त्वाः सेनाय त्वाः सोमभृत इति सोमभृते विष्णवे त्वायातेः धामानि हविषा यजन्ति तातेः विश्वा परिभूरिति परिभूः अस्तु यज्ञम् गयस्फान इति गया स्थानः प्रतरण इति प्रारणः सुवीर इति सुवीरः अवीरहेत्यवीराः प्रेति चरा सोमातुरुजाने आदित्याः सदः असि आदित्याः सदः येति सीता वरुणः असि धृतव्रत इति धृतव्रतः वारुणम् असि संयोरिति संयोः देवानां सख्यात् मा देवानाम् अपसः जिस्महे आपदयैत्यापदयेः त्वाः गृह्णामि परिपदय इति परिपदयेः त्वाः गृह्णामि तनो नप्ते इति तनो नप्ते त्वाः गृह्णामि साक्वराज त्वाः गृह्णामि सक्मन्ने वोजिष्ठाय त्वाः गृह्णामि अनाधृष्टमित्यनाधृष्टम् असि अनाधृष्यमित्यनाधृष्यम् देवानां वोजः अभिजस्तिपात्यभिजस्तिपाः अनभिजस्तेऽन्यमित्यनभिजस्तेऽन्यम् अन्विति मे दीक्षाम् दीक्षापतिरिति दीक्षापतिः मन्यताम् अन्विति तपः तपस्पतिरिति तपः पतिः अञ्जसा सत्यम् उपेति केशम् सुविते महाधाः अकुंसुरकुंसुरित्यकुंसुः अकुंसुः ते देवा सोमायति यायताहम् इन्द्राय एकधनविद इत्येकधनविदेयति तुभ्यम् इन्द्रः प्यायताहम् येति त्वाम् इन्द्राय प्यायस्वायेति प्याय्या सखीने संज्ञामेधया स्वस्ति ते देवा सोमा सुत्याम् श्रीजायेष्टः रायः
येति इषे भगाय ऋतां व्रतवादिभ्यगिद्व्रतवादिभ्यः नमः दिवे नमः पृथिव्यै अग्ने व्रतपदये व्रतापतेः तां व्रतानां व्रतपतिर्व्रतापतिः असीया मम तनोः एषा सा त्वयि या तव तनोः इयं सा मयि सह नौः व्रतपदये व्रतापतेः व्रतिनोः व्रतानि जातेः अग्ने रुद्रिया तस्याः ते स्वाहा याते अग्ने अयासयेत्ययासया रजासयेति रजासया हरासयेति हरा सया तनोः वर्षिष्ठा कक्वरे तेति कक्वरे सा उग्रं वचः अपेति अवधिं पेदं वचः अपेति अवधिं स्वाहा विदितायनीति विद्यायनी मे असि दिग्धायनीति दिग्धायनी मे असि अवतात् महानाचितम् अवतात् महान्यचितं विदे अग्निः नभः नाम अग्ने अङ्गिरहाय पृथिव्याम् असि आयुषा नाम्ना आयेति हीयते ते अनादृष्टमित्यनादृष्टं नाम यज्ञयमुतेनायेति दधे अग्ने अङ्गिरहायः द्वितीयस्यां तृतीयस्यां पृथिव्याम् असि आयुषा नाम्ना आयेति हीयते ते अनादृष्टमित्यनादृष्टं नाम यज्ञयमुतेन त्वायेति सुगंहे असि महिषेः असि वरो प्रथस्व वरुतेः यज्ञवतिरिति यज्ञावतिः तदां ध्रुवा असि देवेभ्यः शुम्भस्व देवेभ्यः शुम्भस्व इन्द्रघोषैति इन्द्रघोषः त्वाः वसुभिरिति वसुभिः पुरस्तात् पातु मनोजवाग्निमनः जवाः त्वाः पितृभिरिति पितृभिः दक्षिणतः पातु प्रजेता इति प्राजयतः त्वा रुद्रयेः पश्चात् पातु विश्वकर्मेति विश्वकर्मा आदित्ययेः उत्तरदैत्युत्तरः पातु सुगंहेः असि सपत्नसाहीति सपत्ना साहि स्वाहा सुगंहेः असि सुप्रजा वनिरिति सुप्रजा वनिः स्वाहा सुगंहेः असि रायस्पोष वनिरिति रायस्पोष स्वाहा सुगंहेः असि आदित्यवनिरित्यादित्यावनिः स्वाहा असि यति वः देवान् देवगतैति देवायते यजमानाय स्वाहा भूतेभ्यः स्वाहा स्वायुरिति विश्वा आयुः असि पृथिवीं दृगंहा ध्रुवाक्षिति ध्रुवाक्षिते असि अन्तरिक्षां दृगंहा अच्युताक्षितित्यच्युताक्षित् असि दिवं दृगंहा अग्नेः भस्म असि अग्नेः पुरीषाम् असि श्रेयोवसि आयत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादवग्रस्तवन्नभितवन्ने ओदनाराजमानः शोभनः शोभमान कल्याः
వెంకటేశు అలమేలు మంగను లంకె శ్రీ వెంకటేశు అలమేలు మంగను దీవించి అంకెల పాన్పు మీద అమరించరు. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికి. युञ्जते धियः विप्राः विप्रस्य बृहतः विपश्चितः वीतिहोत्राः दधेव वयुनाविद् एकः इति मही देवस्य सवितुः परिष्टुतिरिति परे सुधिः सुवागिति सुवाग् देवादुर्याने येति वदा देवस्तुता विदेवासुतवो देवेषु येति घोषेताम् येति नः वीरः जायकताहं कर्मण्यहायं सर्वे अनुजीवामे अनुजीवामायः बहूनाम् असते वशी इदं विष्णुः वीति चक्रमे त्रेधानीति दधे पदं समूढमिति समूढम् अस्यावागुंसुरे इरावती इति रावती धेनुमती इति धेनुमती भूतं सूयवसिनी इति सूयवसिनी
मनवे यशस्ये इति वीति अस्कम्नात् रोदसी इति विष्णुः येते इति राधारा पृथिवीम् अभितः मयूखैः प्राचि इति प्रेति इदम् अध्वरा कल्पयन्ति इति ऊर्ध्वं यज्ञं नयनं माजिह्वरतम् अत्र रमेधां वष्णन्ने पृथिव्याः दिवः वाह विष्णोः उत वाह पृथिव्याः महः वाह विष्णोः उत वाह अन्तरिक्षात् हस्तौ प्रणस्वाहोभिरिति बहोभिः वसौजैः आप्रेति यच्छ दक्षिणात् यति उत सौर्यात् विष्णोः वीर्यानि प्रेति वोचं यः पार्थिवानि विमम इति विममे जागंसि यः अस्कभागते उत्तरमित्युत्तरं सधास्थमिति सधास्थं विचक्रमाण इति विचक्रमाणः त्रेधा उरुगाय इत्युरुगायः विष्णोः रराटम् असि विष्णोः पृष्ठम् असि विष्णोः स्याप्त्रे इति सः विष्णोः स्युः असि विष्णोः ध्रुवौ असि वैष्णवौ असि विष्णवे त्वानुष्वा पाजः प्रसिद्धिमिति प्रास्युः न पृथ्वीं याहि राजा इवामवाणित्यवावाने इभेना दृष्वीम् अन्विति प्रसिद्धिमिति प्रास्युः नृणास्ता असि विद्या रक्षसः तविष्ठैः तव भ्रमासः आसुया पतन्ति अन्विति स्पृशा श्रुता सोषिजानः तपोपुंसि अग्नेः जुह्वाः पतङ्गान् असन्दितः वीति सृजा विश्वक उल्काः प्रदीति स्वसः वीति सृजा तोर्नितमः भवापायोः विषः अस्याः अदब्धाः नः सूरे अघसगं सहित्यघसगं सहायः अन्ति अग्ने आकिहितेः पृथिः येति दधर्षिते उदिति अग्नेः दृष्टा प्रतीयेति धनुष्वानीति अमित्याने ओषताते दिग्महेत किञ्चि दिग्महेते यानः अरादें समिधानेति संविधाना चक्रे निजातां धक्षि अतसं न शुष्कम् ऊर्ध्वः भवा प्रतीति विद्या अधीति अस्मद् आविः कुरुष्वा दैव्यानि अग्नेः अवेति स्थिरा तनुहि यातु यो नाजामिम् अजामिम् प्रेति मृणीः शत्रून् सः ते जानाति सुमतिमिति सुमतिम् यविष्ठायः जीवते ब्रह्मणे गातुम् ऐरते विश्वानि अस्मै सुदिनानीति सुदिनानि राजः जुम्नानि अर्यः वीति दुरः अभीति द्यौतसाः इति अग्नेः अस्तु सुभग इति सुभगः सुदानुरिति सुदानो यः स्वाहा नित्येन अमिषा उक्षैः पिप्रीषति स्वे आयुषि द्रोण इति दुः कोणे विश्वायिर अस्मै सुदिनेति सुदिना सा असते इष्टिः अच्छामि तेः सुमतिमिति सुमतिम् घोषि अर्वागे समिति ते वावाता जरता प्रियं गीः स्वस्वा इति सो अश्वाः त्वाः सुरथा इति सुरथाः मज्जयेमास्मेगिति शत्राणि धारयेः अन्विति जूनेः त्वाः भूरि येति चरेत् उवेति त्मन् दोषावस्तरिति दोषावस्तः दीदिवागुंसं अन्विति जूने क्रीडन्तः त्वाः सुमनस इति सुमनसः सवेमा अभेति जुम्ना तत्शिवागुंसः जनानां यः त्वाः स्वस्व इति अश्वः हिरण्य इति सो हिरण्यः अग्नेः उपयाति उपयाति वसुमतेति वसुमतः सेनाथस्य दाता भवति तस्य सखा यातेः आतिथ्यम् आनुषते रुजामि पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुति सर्वमेवाप्नोति अदायं वै पूर्णाहुतिः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा